सर्वप्रियो नमो नमः। अधुना अहम् एकं लघु स्वल्पं कथयामि संस्कृत। अधुना अहं न केवलं बङ्गभाषया वदामि, किञ्चित् संस्कृतेन वदामि। सर्वे कृपया शृण्वन्तु। भवती अधुना कथम् अस्ति? अहम् अधुना संस्कृतविषये किञ्चित् वदामि। पूर्वं मम धारणा आसीत् संस्कृतभाषा अतीव ब्राह्मणानां भाषा, पण्डितानां भाषा। अनन्तरम् अहं संस्कृतं सम्भाषणशिबिरे पठित्वा तो सा मम धारणा सर्वैव समीचीना। संस्कृतभाषा मम मातृभाषा आसीत्। संस्कृतभाषा मम जननीस्वरूप आसीत्। जलं विना मत्स्य न जीवितं, संस्कृतं विना ज्ञानं विफलं जीवनम् अस्ति वा। यद्यपि अहं प्रतिदिनं 5 शय्यास्थः उत्तिष्ठामि, अनन्तरं पुस्तकं पठामि, तथापि ज्ञानम् अस्ति, सर्वे अहं जानामि। एकम् अहं प्रश्नं पृच्छामि। बन्धुजनः तत्र प्रश्नं पृच्छति, भवती गृहं कुत्र अस्ति? तो तस्याः गृहं भारतवर्षे अस्ति। तर्हि भवती संस्कृतं किमर्थं न बोधयतु? प्रतिदिनं सर्वे किञ्चित् देवनागरी भाषा वदतु। धन्यवादः। नमस्कारम्।